कृष्णाय धर्माय सदोताय नमो नमः। ओम दशमाय ओम अति शिव अति मनुष्यां नमः स्तुते जगत नमो जगत प्रतिष्ठायां रेवं कृष्णाय नमः। या देवी सर्वभूतेषु विष्णुमाया सर्वस्ता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतनहितेषु नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु वृद्धिरूपेण समस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण समस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण समस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु छायारूपेण समस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण समस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण समस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण समस्थिता नमस्तस्यै नमो नमः। ओम या देवी सर्वभूतेषु जातिरूपेण समस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। ओम सर्वमङ्गलमङ्गले शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमस्ते। ओम ह्रीं श्रीं चामुण्डा।